ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். இன்று சோமவாரத்தில் வில்வாஷ்டகம் பாராயணம் செய்வது உயர் பலனை தரும். இதை சொல்வதாலும் சொல்லி அந்த வில்வம் வைத்து அர்ச்சிப்பதாலும் கோடிக்கணக்கான பிறவிகளில் செய்த பாபங்கள் அழிக்கப்படுகின்றன. இந்த மந்திரத்தை கேட்பதாலேயே 7 பிறவிகளில் செய்த பாபங்கள் நீங்குமாம். மற்ற பிறவிகளிலும் செய்த பாபங்கள் இதை பாராயணம் செய்வதால் அழிக்கப்படுகின்றன. அன்றன்று செய்த பாபங்கள் இரவிலும் பகலிலும் அன்றன்று செய்த பாபங்கள் இதை தரிசிப்பதாலேயே அழியும். இதை மனதால் நினைப்பதாலேயே நொடிப்பொழுதிலும் செய்த பாபங்கள் அப்போது உடன் செய்த பாபங்களும் அழிந்து விடுமாம். இதன் உடன் வைத்திருப்பதாலேயே உடல் ஆரோக்கியமாக இருக்கும், பயம் முற்றிலும் அழியும் அப்படின்னு சொல்லப்பட்டிருக்கு. இதோட பலஸ்ருதியில நாம ஸ்தோத்திரத்தை பார்க்கலாம். பில்வ அஷ்டோத்திர சதநாம ஸ்தோத்திரம். ஸ்ரீ கணேஷாய நமஹ. அத பில்வ அஷ்டோத்திர சதநாம ஸ்தோத்திரம். த்ரிதளம் த்ரிகுணாகாரம் த்ரிநேத்ரஞ்ச த்ரியாயுதம் த்ரிஜன்ம பாப சம்ஹாரம் ஏகபில்வம் சிவார்ப்பணம். த்ரிஷாகைः பில்வபத்ரைश्च அச்சித்ரைः கோமலைः சுபைः தவ பூஜாம் கரிஷ்யாமி ஏகபில்வம் சிவார்ப்பணம். சர்வத்ரைலோக்யகர்த்தாரம் சர்வத்ரைலோக்யபாலனம் சர்வத்ரைலோக்யஹர்த்தாரம் ஏகபில்வம் சிவார்ப்பணம். நாகாதிராஜவலயம் நாகஹாரேன பூஷிதம் நாககுண்டல சம்யுக்தம் ஏகபில்வம் சிவார்ப்பணம். அக்ஷமாலாதரம் ருத்ரம் பார்வதி பிரியவல்லபம் சந்திரசேகரமீஷாணம் ஏகபில்வம் சிவார்ப்பணம். த்ரிலோச்சனம் தசபுஜம் துர்காதேகார்ததாரிணம் விபூத்யப்யர்ச்சிதம் தேவம் ஏகபில்வம் சிவார்ப்பணம். த்ரிசூலதாரிணம் தேவம் நாகாபரணசுந்தரம் சந்திரசேகரமீஷாணம் ஏகபில்வம் சிவார்ப்பணம். கங்காதராம்பிகாநாதம் பணிகுண்டலமண்டிதம் காலகாலம் கிரீஷஞ்ச ஏகபில்வம் சிவார்ப்பணம். சுத்தஸ்படிகசங்காசம் க்ஷிதிகண்டம் கிருபாநிதிம் சர்வேஸ்வரம் சதா சாந்தம் ஏகபில்வம் சிவார்ப்பணம். சச்சிதானந்தரூபஞ்ச பரானந்தமயம் சிவம் வாகீஸ்வரம் சிதாகாசம் ஏகபில்வம் சிவார்ப்பணம். க்ஷிபிவிஷ்டம் சஹஸ்ராக்ஷம் கைலாசாச்சலவாசினம் ஹிரண்யபாஹும் சேனான்யம் ஏகபில்வம் சிவார்ப்பணம். அருணம் வாமனம் தாரம் வாஸ்தவ்யம் சைவ வாஸ்தவம் ஜேஷ்டம் கனிஷ்டம் கௌரீஷம் ஏகபில்வம் சிவார்ப்பணம். ஹரிகேஷம் சனந்தீஷம் உச்சைர்கோஷம் சனாதனம் அகோரரூபகம் கும்பம் ஏகபில்வம் சிவார்ப்பணம். பூர்வஜாவரஜம் யாம்யம் சூக்ஷ்மம் தஸ்கரநாயகம் நீலகண்டம் ஜகன்யஞ்ச ஏகபில்வம் சிவார்ப்பணம். சுராश्रयं விஷஹரம் வர்மிணஞ்ச வரூதினம் மகாசேனம் மகாவீரம் ஏகபில்வம் சிவார்ப்பணம். குமாரம் குஷலம் கூப்யம் வதான்யஞ்ச மகாரதம் தௌர்யா தௌர்யஞ்ச தேவ்யஞ்ச ஏகபில்வம் சிவார்ப்பணம். தசகர்ணம் லலாட்டாக்ஷம் பஞ்சவக்த்ரம் சதாசிவம் அசேஷபாபசம்ஹாரம் ஏகபில்வம் சிவார்ப்பணம். நீலகண்டம் ஜகத்வந்தியம் தீனநாதம் மகேஸ்வரம் மகாபாப சம்ஹாரம் ஏகபில்வம் சிவார்ப்பணம். சூடாமணீகிருதவிபும் வலயீகிருதவாசுகிம் கைலாசவாசினம் பீமம் ஏகபில்வம் சிவார்ப்பணம். கற்பூரகுந்ததவளம் நரகார்ணவதாரகம் கருணாமிருத சிந்துஞ்ச. एकबिल्वं शिवार्पणम्। महादेवं महात्मानं भुजङ्गाधिपकङ्कणम् महापापहरं देवम् एकबिल्वं शिवार्पणम्। भूतेशं कण्डपरशुं वामदेवं पिनाकिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्वं शिवार्पणम्। फालेक्षणं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितखट्वाङ्गम् एकबिल्वं शिवार्पणम्। कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्कं वृषभारूढम् एकबिल्वं शिवार्पणम्। सामप्रियं सर्वमयं भस्मोद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्वं शिवार्पणम्। दारिद्र्यदुःखहरणं रविचन्द्रानलेक्षणं मृगपाणिं चन्द्रमौलिम् एकबिल्वं शिवार्पणम्। सर्वलोकभयाकारं सर्वलोकैकसाक्षिणं निर्मलं निर्गुणाकारम् एकबिल्वं शिवार्पणम्। सर्वतत्त्वात्मकं साम्बं सर्वतत्त्वविदूरकं सर्वतत्त्वस्वरूपं च एकबिल्वं शिवार्पणम्। सर्वलोकगुरुं स्थाणुं सर्वलोकवरप्रदं सर्वलोकैकनेत्रं च एकबिल्वं शिवार्पणम्। मन्मथोद्धरणं शैवं भवभर्गं परात्मकं कमलाप्रियपूज्यं च एकबिल्वं शिवार्पणम्। तेजोमयं महाभीमं उमेशं भस्मलेपनं भवरोगविनाशं च एकबिल्वं शिवार्पणम्। स्वर्गापवर्गफलदं रघुनाथवरप्रदं नगराजसुताकान्तम् एकबिल्वं शिवार्पणम्। मञ्जीरपादयुगलं शुभलक्षणलक्षितं फणिराजविराजं च एकबिल्वं शिवार्पणम्। निरामयं निराधारं निस्सङ्गं निष्प्रपञ्चकं तेजोरूपं महारौद्रम् एकबिल्वं शिवार्पणम्। सर्वलोकैकपितरं सर्वलोकैकमातरं सर्वलोकैकनाथं च एकबिल्वं शिवार्पणम्। चित्राम्बरं निराभासं वृषभेश्वरवाहनं नीलग्रीवं चतुर्वक्त्रम् एकबिल्वं शिवार्पणम्। रत्नकञ्चुकरत्नेशं रत्नकुण्डलमण्डितं नवरत्नकिरीटं च एकबिल्वं शिवार्पणम्। दिव्यरत्नाङ्गुलीस्वर्णं कण्ठाभरणभूषितं नानारत्नमणिमयम् एकबिल्वं शिवार्पणम्। रत्नाङ्गुलीयविलसत् करशाकानकप्रभं भक्तमानसगेहं च एकबिल्वं शिवार्पणम्। वामाङ्गभागविलसत् अम्बिकावीक्षणप्रियं पुण्डरीकनिभाक्षं च एकबिल्वं शिवार्पणम्। सम्पूर्णकामदं सौख्यं भक्तेष्टफलकारणं सौभाग्यदं हितकरम् एकबिल्वं शिवार्पणम्। नानाशास्त्रगुणोपेतं स्फुरन्मङ्गलविग्रहं विद्याविभेदरहितम् एकबिल्वं शिवार्पणम्। अप्रमेयगुणाधारं वेदकृद्रूपविग्रहं धर्माधर्मप्रवृत्तं च एकबिल्वं शिवार्पणम्। गौरीविलाससदनं जीवजीवपितामहं कल्पान्तभैरवं शुभ्रम् एकबिल्वं शिवार्पणम्। सुखदं सुखनाशं च दुःखदं दुःखनाशनं दुःखावतारं भद्रं च एकबिल्वं शिवार्पणम्। सुखरूपं रूपनाशं सर्वधर्मफलप्रदम् अतीन्द्रियं महामायम् एकबिल्वं शिवार्पणम्। सर्वपक्षिमृगाकारं सर्वपक्षिमृगाधिपं सर्वपक्षिमृगाधारम् एकबिल्वं शिवार्पणम्। जीवाध्यक्षं जीववन्द्यं जीवजीवनरक्षकं जीवकृज्जीवहरणम् एकबिल्वं शिवार्पणम्। विश्वात्मानं विश्ववन्द्यं वज्रात्मा वज्रहस्तकं वज्रेशं वज्रभूषं च एकबिल्वं शिवार्पणम्। गणाधिपं गणाध्यक्षं प्रलयानलनाशकं जितेन्द्रियं वीरभद्रम् एकबिल्वं शिवार्पणम्। त्र्यम्बकं मृडं शूरं अरिषड्वर्गनाशनं दिगम्बरं क्षोभनाशम् एकबिल्वं शिवार्पणम्। कुन्देन्दुशङ्कधवलं भगनेत्रभिदुज्ज्वलं कालाग्निरुद्रं सर्वज्ञम् एकबिल्वं शिवार्पणम्। कम्बुग्रीवं कम्बुकण्ठं धैर्यदं धैर्यवर्धकं शार्दूलचर्मवसनम् एकबिल्वं शिवार्पणम्। जगदुत्पत्तिहेतुं च जगत्प्रलयकारणं पूर्णानन्दस्वरूपं च एकबिल्वं शिवार्पणम्। सर्गकेशं महत्तेजं पुण्यश्रवणकीर्तनं ब्रह्माण्डनायकं तारम् एकबिल्वं शिवार्पणम्। मन्दारमूलनिलयं मन्दारकुसुमप्रियं वृन्दारकप्रियतरम् एकबिल्वं शिवार्पणम्। महेन्द्रियं महाबाहुं विश्वासपरिपूरकं सुलभासुलभं लभ्यम् एकबिल्वं शिवार्पणम्। बीजाधारं बीजरूपं निर्बीजं बीजवृद्धिदं परेशं बीजनाशं च एकबिल्वं शिवार्पणम्। युगाकारं युगाधीशं युगकृद्युगनाशनं परेशं बीजनाशं च एकबिल्वं शिवार्पणम्। दूर्जटिं पिङ्गळजटं जटामण्डलमण्डितं कर्पूरगौरं गौरीशम् एकबिल्वं शिवार्पणम्। सुरावासं जनावासं योगीशं योगिपुङ्गवं योगदं योगिनां सिंहम् एकबिल्वं शिवार्पणम्। उत्तमानुत्तमं तत्त्वम् अन्धकासुरसूदनं भक्तकल्पद्रुमस्तोमम् एकबिल्वं शिवार्पणम्। विचित्रमाल्यवसनं दिव्यचन्दनचर्चितं विष्णुब्रह्मादिवन्द्यं च एकबिल्वं शिवार्पणम्। कुमारं पितरं देवं श्रितचन्द्रकलानिधिं ब्रह्मशत्रुं जगन्मित्रम् एकबिल्वं शिवार्पणम्। लावण्यमधुराकारं करुणारसवारधिं भ्रुवोर्मध्ये सहस्रार्चिम् एकबिल्वं शिवार्पणम्। जटाधरं पावकाक्षं वृक्षेशं भूमिनायकं कामदं सर्वदा गम्यम् एकबिल्वं शिवार्पणम्। शिवं शान्तं उमानाथं महाध्यानपरायणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम्। वासुक्युरगहारं च लोकानुग्रहकारणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम्। शशाङ्कधारिणं भर्गं सर्वलोकैकशङ्करं शुद्धं च शाश्वतं नित्यम् एकबिल्वं शिवार्पणम्। शरणागतदीनार्थ परित्राणपरायणम् गम्भीरं च वषट्कारम् एकबिल्वं शिवार्पणम्। भोक्तारं भोजनं भोज्यं जेतारं जितमानसं करणं कारणं जिष्णुम् एकबिल्वं शिवार्पणम्। क्षेत्रज्ञं क्षेत्रपालं च परार्धैकप्रयोजनं व्योमकेशं भीमवेशम् एकबिल्वं शिवार्पणम्। भवज्ञं तरुणोपेतं चोरिष्टं यमनाशनं हिरण्यगर्भं हेमाङ्गम् एकबिल्वं शिवार्पणम्। दक्षं चामुण्डजनकं मोक्षदं मोक्षनायकं हिरण्यदं हेमरूपम् एकबिल्वं शिवार्पणम्। महाश्मशाननिलयं प्रच्छन्नस्फटिकप्रभं वेदास्यं वेदरूपं च एकबिल्वं शिवार्पणम्। स्थिरं धर्मम् उमानाथं ब्रह्मण्यं चाश्रयं विभुं जगन्निवासं प्रथमम् एकबिल्वं शिवार्पणम्। रुद्राक्षमालाभरणं रुद्राक्षप्रियवत्सलं रुद्राक्षभक्तसंस्तोमम् एकबिल्वं शिवार्पणम्। फणीन्द्रविलसत्कण्ठं भुजङ्गाभरणप्रियं दक्षाध्वरविनाशं च एकबिल्वं शिवार्पणम्। नागेन्द्रविलसत्कर्णं महीन्द्रवलयावृतं मुनिवन्द्यं मुनिश्रेष्ठम् एकबिल्वं शिवार्पणम्। मृगेन्द्रचर्मवसनं मुनीनाम् एकजीवनं सर्वदेवादिपूज्यं च एकबिल्वं शिवार्पणम्। निधनेशं धनाधीशम् अपमृत्युविनाशनं लिङ्गमूर्तिमलिङ्गात्मम् एकबिल्वं शिवार्पणम्। भक्तकल्याणदं व्यस्तं वेदवेदान्तसंस्तुतं कल्पकृत्कल्पनाशं च एकबिल्वं शिवार्पणम्। घोरपातकदावाग्निं जन्मकर्मविवर्जितं कपालमालाभरणम् एकबिल्वं शिवार्पणम्। मातङ्गचर्मवसनं विराड्रूपविदारकं विष्णुक्रान्तमनन्तं च एकबिल्वं शिवार्पणम्। यज्ञकर्मफलाध्यक्षं यज्ञविघ्नविनाशकं यज्ञेशं यज्ञभोक्तारम् एकबिल्वं शिवार्पणम्। कालाधीशं त्रिकालज्ञं दुष्टनिग्रहकारकं योगिमानसपूज्यं च एकबिल्वं शिवार्पणम्। महोन्नतमहाकायं महोदरमहाभुजं महावक्त्रं महावृद्धम् एकबिल्वं शिवार्पणम्। सुनेत्रं सुललाटं च सर्वभीमपराक्रमं महेश्वरं शिवतरम् एकबिल्वं शिवार्पणम्। समस्तजगदाधारं समस्तगुणसागरं सत्यं सत्यगुणोपेतं एकबिल्वं शिवार्पणम्। माघकृष्णचतुर्दश्यां पूजार्थं च जगद्गुरोः दुर्लभं सर्वदेवानां एकबिल्वं शिवार्पणम्। तत्रापि दुर्लभं मन्येत् न भूमासेन्दुवासरे प्रदोषकाले पूजायाम् एकबिल्वं शिवार्पणम्। तटाकं धननिक्षेपं ब्रह्मस्थाप्यं शिवालयं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। तुलसी बिल्वनिर्गुण्डी जम्बीरामलकं तथा पञ्चबिल्वमिति ख्यातम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रैश्च पूजयेन्नन्दिकेश्वरम् मुच्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम्। सालङ्कृता शतवृत्ता कन्याकोटिसहस्रकम् साम्राज्यपृथ्वीदानञ्च एकबिल्वं शिवार्पणम्। दन्त्यश्वकोटिदानानि अश्वमेधसहस्रकम् सवत्सधेनुदानानि एकबिल्वं शिवार्पणम्। चतुर्वेदसहस्राणि भारतादिपुराणकम् साम्राज्यपृथ्वीदानञ्च एकबिल्वं शिवार्पणम्। सर्वरत्नमयं मेरुं काञ्चनं दिव्यवस्त्रकं तुलाभागं शतावर्तम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतं बिल्वं योर्चयेल्लिङ्गमस्तके अधर्वोक्तम् अदेव्यस्तु एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासञ्च कालभैरवदर्शनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतश्लोकैः स्तोत्राद्यैः पूजयेद्यथा त्रिसन्ध्यं मोक्षमाप्नोति एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्राणां भूहिरण्यसहस्रकं सर्वक्रतुमयं पुण्यम् एकबिल्वं शिवार्पणम्। पुत्रपौत्रादिकं भोगं भुक्त्वा चात्रयतेप्सितम् अन्ते च शिवसायुज्यम् एकबिल्वं शिवार्पणम्। विप्रकोटिसहस्राणां वित्तदान च यत्फलम् तत्फलं प्राप्नुयात् सत्यम् एकबिल्वं शिवार्पणम्। त्वन्नाम कीर्तनं तत्त्वं तव पादाम्बुयः पिबेत् जीवन्मुक्तो भवेन्नित्यम् एकबिल्वं शिवार्पणम्। अनेकदानफलदम् अनन्तसुकृतादिकम् तीर्थयात्राखिलं पुण्यम् एकबिल्वं शिवार्पणम्। त्वं मां पालय सर्वत्र पदध्यानकृतं तव भवनं शाङ्करं नित्यम् एकबिल्वं शिवार्पणम्। उमया सहितं देवं सवाहनगणं शिवं भस्मानुलिप्त सर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामसहस्राणि विप्राणां शतकोटिकं यज्ञकोटिसहस्राणि एकबिल्वं शिवार्पणम्। अज्ञानेन कृतं पापं ज्ञानेनाभिकृतं च यत् तत्सर्वं नाशमायातु एकबिल्वं शिवार्पणम्। अमृतोद्भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकाघातात् कण्टकेभ्यो हि मानवाः। एकैकबिल्वपत्रेण कोटियज्ञफलं भवेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। एककाले पठेन्नित्यं सर्वशत्रुनिवारणं द्विकाले च पठेन्नित्यं मनोरथफलप्रदम् त्रिकाले च पठेन्नित्यम् आयुर्वर्ध्योधनप्रदम् अचिरात् कार्यसिद्धिं च लभते नात्र संशयः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः लक्ष्मीप्रीप्तिः शिवावासः शिवेन सह मोदते। कोटिजन्म कृतं पापम् अर्चनेन विनश्यति। सप्तजन्मकृतं पापं श्रवणेन विनश्यति। जन्मान्तरकृतं पापं पठनेन विनश्यति। दिवारात्रकृतं पापं दर्शनेन विनश्यति। क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति। पुस्तकं धारये देहि आरोग्यं भयनाशनम्। पुस्तकं धारये देहि आरोग्यं भयनाशनम्। इति श्रीबिल्वाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं। श्रीगुरुभ्यो नमः।